गुरुगणपति निदीना धि हृदय मन्दिरदोळेना भक्ति पत्रे पुष्पलिन्द अर्चन नमिसु र्चिसि नमिषु वेनु ब्रह्मा गर्पितभावदि निर्मलमनदिन्दली वरकर्मयो वदनैवेद्यविरिसुवे शुद्धभावदि नमिसि नैवेद्यज्ञाभावदोळिरिसि नैवेद्यवयज्ञाभावदोळिरिसि नामजपगळिन्दली अज्ञानावनिर्मूलगोत्तलि ಜ್ಞಾನ ಜ್ಯೋತಿಯ ನಿತ್ಯ ಬೆಳಗಿಸಿ ಚಿತ್ತ ಆರತಿ ಪ್ರಜ್ಞಾನದ ಆರತಿ ಬೆಳಗುವೆನು ಶುದ್ಧಾಂತರಂಗದಲಿ सत्यद पूजे व्यत्ययविल्लदले आत्मदेवनयेकान्तदिबेरे युत एकारति यतुवे नोडु एकनागिरु य नो णुये कना गिरुवे चिन्तिताथवनिडुवा वरमोक्षव सुलभदि करुणेषु वा सुन्दरसुज्ञानसुरगियहारदनो ग्रह वि आत्मा ज्ञानमन्दारवनुमुडिसो आत्माज्ञानमन्दारवनुमुडिसो नित्यनिरञ्जनगे रञ्जिपमानसार्चने चेतनगे सत्यदि सकलरहृदयाभाषितनि गे अच्युतानं तनि गे गुरुरूपदनित्यं तरणगे गुरुरूपदनित्यं तरणगे चित् चिन्मयतत्व वा नित्यदि तन्ना मनदोळर्चने माडुवा व्यर्थवा गदे जन्म पडयुव श्रीविष्णु परमापद गुरुनुवा क्यदनिजदर्थवा गुरुनुवा क्यद निजदर्थवा